श्रीविष्णुरक्षास्तोत्रम् अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जङ्गे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभस्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत् वेतालग्रहराक्षसात् पुनर्यस्येत प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायण सङ्घी नीलजीमूतसन्निभः ऊर्ध्वमिन्दिवर्षामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णु पद्मकिञ्जलकसन्निभः आग्रे यामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिनेर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्ष श्रीधर पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्ति सर्वाद्य सर्वतोमुखः इन्द्रगोपप्रभपायात् पाशहस्तो पराजितः सभायान्तरे देह माव्या दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्दशो जायते नरः सर्वे सुनिर्हरिर्मन्त्र वर्गेशवेवं विधिर्मतः अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जङ्गे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभस्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत् वेतालग्रहराक्षसात् पुनर्यस्येत प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायण सङ्घी नीलजीमूतसन्निभः ऊर्ध्वमिन्दिवर्षामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णु पद्मकिञ्जलकसन्निभः आग्रे यामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिनेर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्ष श्रीधर पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्ति सर्वाद्य सर्वतोमुखः इन्द्रगोपप्रभपायात् पाशहस्तो पराजितः सभायान्तरे देह माव्या दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्दशो जायते नरः सर्वे सुनिर्हरिर्मन्त्र वर्गेशवेवं विधिर्मतः अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जङ्गे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः
श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभस्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जप काले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्यस्येत प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणसङ्घी नीलजीमूतसन्निभः ऊर्ध्वमिन्दिवर्षामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधग्विष्णु पद्मकिञ्जलकसन्निभः आग्रे यामरविन्दाक्षो मुसलीमधुसूदनः त्रिविक्रमः खड्गपाणिनेर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्ष श्रीधर पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्ति सर्वाद्य सर्वतोमुखः इन्द्रगोपप्रभपायात् पाशहस्तो पराजितः सभायान्तरे देह माव्यादामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरम् प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्दशो जायते नरः सर्वे सुनिर्हरिर्मन्त्र वर्गेशवेवं विधिर्मतः अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जङ्गे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभस्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जप काले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्यस्येत प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणसङ्घी नीलजीमूतसन्निभः ऊर्ध्वमिन्दिवर्षामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधग्विष्णु पद्मकिञ्जलकसन्निभः आग्रे यामरविन्दाक्षो मुसलीमधुसूदनः त्रिविक्रमः खड्गपाणिनेर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्ष श्रीधर पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्ति सर्वाद्य सर्वतोमुखः इन्द्रगोपप्रभपायात् पाशहस्तो पराजितः सभायान्तरे देह माव्यादामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरम् प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्दशो जायते नरः सर्वे सुनिर्हरिर्मन्त्र वर्गेशवेवं विधिर्मतः अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जङ्गे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभस्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जप काले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्यस्येत प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु
चक्री जाम्बूनदप्रभः पश्चान्नारायणसङ्घी नीलजीमूतसन्निभः ऊर्ध्वमिन्दिवर्षामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधग्विष्णु पद्मकिञ्जलकसन्निभः आग्रे यामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्पाणिनैर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्ष श्रीधर पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्ति सर्वाद्य सर्वतोमुखः इन्द्रगोप प्रभोपायात् पाशहस्तो पराजितः सभायान्तरे देह माव्या दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरम् प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्दशो जायते नरः सर्वे सुनिर्हरिर्मन्त्र वर्गेशवेवं विधिर्मतः अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जङ्गे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम पद्मनाभस्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जप काले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्यस्येत प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणसङ्घी नीलजीमूतसन्निभः ऊर्ध्वमिन्दिवर्षामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधग्विष्णु पद्मकिञ्जलकसन्निभः आग्रे यामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्पाणिनैर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्ष श्रीधर पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्ति सर्वाद्य सर्वतोमुखः इन्द्रगोप प्रभोपायात् पाशहस्तो पराजितः सभायान्तरे देह माव्या दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरम् प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्दशो जायते नरः सर्वे सुनिर्हरिर्मन्त्र वर्गेशवेवं विधिर्मतः अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जङ्गे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम पद्मनाभस्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जप काले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्यस्येत प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणसङ्घी नीलजीमूतसन्निभः ऊर्ध्वमिन्दिवर्षामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधग्विष्णु पद्मकिञ्जलकसन्निभः आग्रे यामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्पाणिनैर्
रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यशन्निवः ऐसान्यां पुण्डरीकाक्ष श्रीधर पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्ति सर्वाद्य सर्वतोमुखः इन्द्रगोप प्रभोपायात् पाशहस्तो पराजितः सौभायान्तरे देह माव्या दामोदरो हरिः एवं सर्वत्र निश्छिद्रम् नाम 12 पञ्जरम् प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षा विधायाथ दुर्दशो जायते नरः सर्वे सुनिर्हरिर्मन्त्र वर्गेशवेवं विधिर्मतः अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जङ्गे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम पद्मनाभस्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जप काले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्यस्येत प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायण सङ्घी नीलजीमूतसन्निभः ऊर्ध्वमिन्दिवर्षामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधग्विष्णु पद्मकिञ्जलकसन्निभः आग्रे यामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिनेर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यशन्निवः ऐसान्यां पुण्डरीकाक्ष श्रीधर पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्ति सर्वाद्य सर्वतोमुखः इन्द्रगोप प्रभोपायात् पाशहस्तो पराजितः सौभायान्तरे देह माव्या दामोदरो हरिः एवं सर्वत्र निश्छिद्रम् नाम 12 पञ्जरम् प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षा विधायाथ दुर्दशो जायते नरः सर्वे सुनिर्हरिर्मन्त्र वर्गेशवेवं विधिर्मतः अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जङ्गे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम पद्मनाभस्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जप काले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्यस्येत प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायण सङ्घी नीलजीमूतसन्निभः ऊर्ध्वमिन्दिवर्षामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधग्विष्णु पद्मकिञ्जलकसन्निभः आग्रे यामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिनेर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यशन्निवः ऐसान्यां पुण्डरीकाक्ष श्रीधर पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्ति सर्वाद्य सर्वतोमुखः इन्द्रगोप प्रभोपायात्
पाशहस्तो पराजितः सभायान्तरे देह माव्या दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरम् प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षा विधायाथ दुर्दशो जायते नरः सर्वे सुनिर्हरिर्मन्त्र वर्गेशवेवं विधिर्मतः अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जङ्गे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभस्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यश्च चाङ्गेषु जप काले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्यस्येत प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायण सङ्घी नीलजीमूतसन्निभः ऊर्ध्वमिन्दिवर्षामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णु पद्मकिञ्जलकसन्निभः आग्रे यामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्पाणिनैर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्ष श्रीधर पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्ति सर्वाद्य सर्वतोमुखः इन्द्रगोपप्रभपायात् पाशहस्तो पराजितः सभायान्तरे देह माव्या दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरम् प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षा विधायाथ दुर्दशो जायते नरः सर्वे सुनिर्हरिर्मन्त्र वर्गेशवेवं विधिर्मतः अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जङ्गे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभस्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यश्च चाङ्गेषु जप काले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्यस्येत प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायण सङ्घी नीलजीमूतसन्निभः ऊर्ध्वमिन्दिवर्षामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णु पद्मकिञ्जलकसन्निभः आग्रे यामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्पाणिनैर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्ष श्रीधर पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्ति सर्वाद्य सर्वतोमुखः इन्द्रगोपप्रभपायात् पाशहस्तो पराजितः सभायान्तरे देह माव्या दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरम् प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षा विधायाथ दुर्दशो जायते नरः सर्वे सुनिर्हरिर्मन्त्र वर्गेशवेवं विधिर्मतः इति श्री विष्णुरक्षास्तोत्रम्
श्रीनारायणार्पणमस्तु। ॐ श्रीनारायणाय नमः।